अथ ऋग्वेदे द्वितीयाष्टके सप्तमोऽध्यायः। ॐ सेवामविद्धि प्रभृतीय ईशिषेया विधेमनवया महागिरा यथा नो मीढ्वांस्तवते सखातव बृहस्पते सीषधः सोतनो मतिम् यो नन्त्वान्यनमन्योजसोदादर्दर्मन्युनाशम्बराणिवि राज्यावयदच्युता ब्रह्मणस्पतिराजाविशद्वसुमन्तम् विपर्वतम् तद्देवानां देवतमाय कर्त्वमश्रथ्नम् दृळ्हाव्रदन्तवीडिता उद्गाजदभिनद्ब्रह्मणा बलमगोहत्तमोऽव्यचक्षयत्स्वाहा अश्मास्यमवतम् ब्रह्मणस्पतिर्मधुधारमभियमोजसा तृणत् तमेव विश्वे पपिरे स्वर्दृशो बहुसाकं सिसिचुरुत्समुद्रिणम् सनाता काचिद्भुवना भवीत्वा माद्भिः शरद्भिर्दुरो वरन्तवः अयतन्ताचरतो अन्यदन्यदित्याचकारवयुना ब्रह्मणस्पतिः अभिनक्षन्तो अभियेतमानशुर्निधिं पणीनां परमङ्गुहाहितम् ते विद्वांसः प्रतिचक्ष्यानृता पुनर्यत उपायन्तदुदीयुराविशम् ऋतावाहानः प्रतिचक्ष्यानृता पुनरात आतस्थुः कवयो महस्पथः ते बाहुभ्यान्धमिदमग्निमश्मनिनकिश्वो अस्त्यरणो जहुर्हितम् ऋतज्येन क्षिप्रेण ब्रह्मणस्पतिर्यत्र वष्टिप्रतदश्नोति धन्वना तस्य साध्वीरिषभोजाभिनस्यति नृचक्षसो दृशये कर्णयो नयः ससन्नयः स विनयः पुरोहितः स सुष्ठुतः स युधि ब्रह्मणस्पतिः चाक्ष्मो यद्वाजं भरते मदीधनादित्सूर्यस्तपतितः प्यतुर्वृथाः विभुः प्रभुः प्रथमं मेहनावतो बृहस्पतेः सुविदत्राणिराध्या इमा सातानि वेन्यस्य वाजिनो येन जनाः उभये भुञ्जते विशाः यो वरे वृजने विश्वथाः विभुर्महामुरण्वः शवसा ववक्षिथा स देवो देवान् प्रतिपप्रथे पृथुविश्वे दुता परिवोर्ब्रह्मणस्पतिः विश्वं सत्यं मघवानायुवोरितापश्चन प्रमिनन्ति व्रतं वा अच्छेन्द्रा ब्रह्मणस्पति हविर्नोन्नयुजेव वाजिना जिगातम् उताशिष्ठा अनुशृण्वन्ति वह्नयः सभेयो विप्रो भरते मतीधनाः वीडुद्वेषा अनुवशर्णमादधिः सह वाजी समिथे ब्रह्मणस्पतिः ब्रह्मणस्पतेरभवद्यथा वशं सत्यो मन्युर्महि कर्मा करिष्यतः योगा उदाजत्स दिवे विचाभजन्महीवरीतिः शवसा सरत्पृथक् ब्रह्मणस्पते सुयमस्य विश्वः राजस्यामरथ्यो वयस्वतः वीरेषु वीराम् उपवृन्धिनस्पय्यदीशाः नो ब्रह्मणा वेशिमेहवम् ब्रह्मणस्पते त्वमस्य यन्ता सूक्तस्य बोधितनयम् च जिन्व विश्वं तद्भद्रं यदवन्ति देवा बृहद्वदेम विदथे सुवीराः इन्धाः नो अग्निं वनवद्वनुष्यतः कृतब्रह्मा शोषुभद्रातहव्य इत् जातेन जातमति सप्रसरसृते यय्युजं कृते ब्रह्मणस्पतिः वीरेभिर्वीरान् वनवद्वनुष्यतो गोभीरयिं पप्रथद्गोधदिग्मनाः लोकं च तस्य तनयं च वर्धते यय्युजं कृणुते ब्रह्मणस्पतिः सिन्धुर्नक्षोदशिमीवां मृगायतो वृषेव वध्रीङ्रभिवष्ट्योजसा अग्नेरिव प्रसितिर्नाह वर्तवे यय्युजं कृणुते ब्रह्मणस्पतिः तस्मा हर्षन्ति दिव्या असश्च तस्य सद्भभिः प्रथमो गोषु गच्छति अनिभृष्टतविशिर्हन्त्योजसा यय्युजं कृणुते ब्रह्मणस्पतिः तस्मा इद्विश्वे धुनयन्त सिन्धवोच्छिद्रा शर्मदधिरे पुरोणि देवानां सुम्ने सुभगः स एतते यय्युजं कृणुते ब्रह्मणस्पतिः। ऋजुरिच्छंसो वनवत्मनुष्यतो देहे भयन्निददेहे भयन्तमभ्यसत् सुप्रावेरिद्वनवत्पृत्सु दुष्टरयज्वेदयज्योर्विभजाति भोजनम् यजस्ववीरप्रविहिमनायतो भद्रम् मनः कृणुष्व वृत्रतूर्ये अविष्कृणुष्व सुभगो यथा ससि ब्रह्मणस्पतेरव आवृणीमहे स इज्जनेन स विशासजन्मना स पुत्रैर्वाजम् भरते धनानृभिः देवानां यः पितरमाविवासति श्रद्धामना हविषा ब्रह्मणस्पतिम् यो अस्मै हव्यैर्घृतवद्भिरविधत्प्रदम् राजानयति ब्रह्मणस्पतिः उरुष्यतीमंहसो रक्षतीरिशो ॐ नोश्चिदस्मा उरुचक्रिरद्भुतः इमा गिर आदित्येभ्यो घृतस्नोः सनाद्राजभ्यो जुह्वा जुहोमि शृणोतु मित्रो अर्यमा भगो नस्तु विजातो वरुणो दक्षो अंशाः इमं स्तोमं सक्रतवो मे अद्य मित्रो अर्यमा वरुणो जुषन्त आदित्यासशुचयो धारभूता अवृजिना अनवद्या अरिष्टाः त आदित्यास उरवो गभीरा अदब्धासो दिप्सन्तो भूर्यक्षाः अन्तः पश्यन्ति वृजिनोत साधु सर्वं राजभ्यः परमाचिदन्ति धारयन्त आदित्यासो जगत्स्था देवा विश्वस्य भुवनस्य गोपाः दीर्घाधियो रक्षमाणा असुर्यमृता वा नश्चयमाना ऋणानि विद्यामादित्या अवसोमो अस्य यदर्यमन्भय आचिन्मयोभू युष्माकम् मित्रावरुणा प्रणीतौ परिष्वभ्रेव दुरितानि वृज्याम् सुगो हि वो अर्यमन्मित्रपन्थाः अनृक्षरो वरुणसाधुरस्ति तेनादित्या अधिवोचता नो यच्छता नो दुष्परिहन्तु शर्म विपर्तु नो अदितिराजपुत्रादिद्वेषांस्यर्यमा सुगेभिः बृहन्मित्रस्य वरुणस्य शर्मोपस्याम पुरुवीरा अरिष्टाः तिस्रो भूमीर्धारयन्त्रीं घृतद्योन्त्रीणिं व्रता विदधे अन्तरेषाम् ऋतेनादित्या महिवो महित्वं तदर्यमन् वरुणमित्रचारु त्रिरोचना दिव्याधारयन्त हिरण्ययाशुचयो धारभूताः अस्वप्नयो अनिमिषा अदब्धा उरुशंसा ऋजवे मर्त्याय त्वं विश्वेषां वरुणासि राजा ये च देवा असुरये च मर्ताः शतन्नो रास्वशरदो विचक्षे श्यामायोंषि सुधितानि पूर्वा न दक्षिणा विचिकितेन संयान प्राचीनमादित्यानोदपश्चा वाक्याचिद्वसमोधीर्याचिद्युष्मानीतो अभयं ज्योतिरश्याम् यो राजभ्यर्तनिभ्यो ददाशयं वर्धयन्ति पुष्टयश्च नित्याः स देवान्यादिप्रथमो रथेन वसुता वा विदथेषु प्रशस्तः शुचिरपः सूयवसा अदब्ध उपक्षेति वृद्धवयाः सुवीराः न किष्टं घ्नन्ति तो न दूराद्यादित्यानां भवति प्रणीतौ अदिते मित्रवरुणोतमृणयद्वो वयं च क्रमागच्चिरागाः उर्वश्यामभयं ज्योतिरिन्द्रमानो दीर्घा अभिनशन्तमिस्राः उभे अस्मै पीपयतः समीची दिवो वृष्टिं सुभगो नाम पुष्यन् उभाक्षया वाजयन्यादिवृत्सुभावर्धौ भवतः साधु अस्मै यावो माया अभिद्रुहे यदद्राः पाशाः आदित्यारिपवे विचृत्ताः पश्वीवताम् अतिये संरथेनारिष्टा उरावा शर्मन् स्याम माहं मघो नो वरुणप्रियस्य भूरिदाव्न आविदं शूनमापेः मारायो राजन् सुयमानवस्थां बृहद्वदेम विदधे सुवीराः इदं कवेरादित्यस्य स्वराजो विश्वानि शान्त्यभ्यस्तु मह्ना अतियो मन्द्रो यजथाय देवः सुकीर्तिं भिक्षे वरुणस्य भूरेः तव व्रते सुभगाः सस्यामस्वाध्यो वरुणतुष्टुवांसाः उपायन उषसां गोमतीनामग्नयो न जरमाणा अनुद्यून तपस्याम पुरुवीरस्य शर्मन् वरुशंसस्य वरुणप्रणेतः। यूयन्नः पुत्रा अदितेरदब्धा अभिक्षमध्वं युज्याय देवाः। प्रसीमादित्यो असृजद्विधर्तामृतं सिन्धवो वरुणस्य यन्ति न श्राम्यन्ति न विमुचन्त्येते वयो न वक्तोरघुया परिज्मन्। विमच्छ्रथाय रशनामिवागरुध्यामदे वरुणकामृतस्य मातन्तुश्चेदिवयतोऽधियं मे मात्राशार्यपसः पुरऋतोः। अपोऽसुं यक्षवरुणमिय संवत्सम्राडृता वोऽनुमागृभाय तामे एव वत्साद्विमुमुक्त्यं मोह न हि त्वदारे निमिषश्चरेशे। मानो पथैर्वरुणयेत इष्टावेनः कृण्वन्तमसुरभ्रीणन्ति मा ज्योतिषः प्रवसथानि गन्मविसुमृतः शिश्वतो जीवसेनः। नमः पुरा ते वरुणोतनूनमुता परन्तु विरातब्रवाम त्वे हि कं पर्वतेन श्रितान्यप्रच्युतानि दूळभवृतानि परर्णासा वीरथमत्कृतानि माहं राजन्नन्यकृतेन भोजम्। अव्युष्टा इन्नु भूयसीरुषा सहानो जीवान् वरुणतासु शाधि। यो मे राजन्युज्यो वासखाः वा स्वप्ने भयं वीरवे मह्यमाः। स्तेनो वायो दिप्सति नो मृगो वा त्वं तस्मात् वरुणपाह्यस्मान्। माहं मखो नो वरुणप्रियस्य भूरिदाव्नः शूनमापेः। मारायो राजन् सुयमानवस्थां बृहद्वदेम विदथे सुवीराः। धृतौ व्रता आदित्या इशिरा आरे मत्कर्तरः सूरिवागाः। शृण्वतो वो वरुणमित्रदेवाः भद्रस्य विद्वामवसे हुवेवः। यूयं देवाः प्रमतिर्यूयमोजो यूयं देशांसि तनुतर्युजोत। अभिक्षत्तारो अभिचक्षमध्वमद्याजना मृळयता परञ्च किमो नवः कृणवामापरेण किं सनेन वसवाप्येन। यूयन्नो मित्रावरुणादिते च स्वस्तिमिन्द्रामरुतो दधात। हये देवा यूयमिदापयस्थते मृळतनाथमानाय मह्यम्। मा वो रथो मध्यमवानृते भून्मा युष्मावत्स्वापिशुश्रमिष्म। प्रव एको मिमय भूर्या गोयन्मा पितेव कितवं शशास। आरे पाशा आरे अघानि देवा मामाधिपुत्रे विमिमग्रभीष्ट। अर्वाञ्चो अद्या भवता यजत्रा आमोहार्तिभयमानो व्ययेयम्। त्राध्वन्नो देवानिजुरो मृगस्य त्राध्वं कर्तादवपदो यजत्राः। माहं मको नो वरुणप्रियस्य भूरिदाव्न आविदं शूनमापेः। मा रायो राजन् सुजमादवस्थां बृहद्वदेम विदथे सुवीराः। ऋतं देवाय कृण्वते सवित्र इन्द्रायाहिघ्नेन रमन्त आपाः। अहरहर्यात्यक्तुरपाङ्कियात्या प्रथमः सर्ग आसाम्। यो वृत्रायसि नमत्राभरिष्यत्प्रतञ्जनित्रे विदुष उवाच। पथो रदन्तेरनुजोषमस्मै दिवे दिवे धुनयो यन्त्यर्थम्। ऊर्ध्वो ह्यस्थादध्यन्तरिक्षेधाः वृत्राय प्रवधम् जभार। मिहं वसा न उपहीमदुद्रोत्तिग्मायुधो अजयच्छत्रुमिन्द्राः। बृहस्पते तपुषास्नेव वीरान्। यथा जघन्थदृशता पुराचिदेवाजहि शत्रुमस्माकमिन्द्र। अवक्षिपदिवो अश्मानमुच्चायेन शत्रुम् मन्दसानो निजूर्वाः। तोकस्य सातौ तनयस्य भूरेरस्मान् अर्थम् कृणुतादिन्द्रगोनाम्। प्रहिक्रतुम् बृहतोऽयम् वनुथो रध्रस्य स्थो यजमानस्य चोदौ। इन्द्राः सोमायुवमस्मान् भयस्थे कृणुतमुलोकम्। नमानमन्नश्रमन्नोदतन्द्रन्नवो चाममासु नोदेति सोमम्। यो मे मृणाद्यो ददद्यो निबोधाद्यो माः सुन्वन्तमुपगोभिरायत्। सरस्वति त्वमस्मान् दृशति जेषि शत्रून्। यञ्चिच्छर्थम् तन्तविषीयमाणमिन्द्रो हन्ति वृषभम् षण्डिकानाम्। यो नस्तनुत्य उत वाजिघत्नुरभिख्यायतन्ति गितेन विद्या। बृहस्पत आयुधैर्जेषि शत्रून् गृहेरीशम् तम् परिधेहि राजन्। अस्माकेभिः सत्पतिः शूरशूरैर्वीर्याः कृतियानि ते कर्त्वानि। ज्योगभूवन्ननुधूपितासो हत्वीतेषामाभरा नो वसूनि। तं वश्यर्थं मारुतं सुम्नयुर्गिरो बभ्रुवे नमसा दैव्यञ्जनम्। यथा आरयिं सर्ववीरन्नशामः अपत्यसा श्रुत्यं दिवे दिवे। अस्माकं मित्रावरुणावतं रथमादित्ये रुद्रैर्वसुभिः स चाभुवा। प्रयद्वयो न वप्तन्वस्मनस्परिश्रवस्य वो ऋषीवन्तो वनर्षदाः। अधस्मान उदवता सजोषसो रथं देवासो अभिविक्षुवाजयम्। यदा शवः पत्याः विस्तित्रतो रजः पृथिव्याः सा नो जङ्घनन्तपाणिभिः। उतस्य न इन्द्रो विश्वदर्शनिर्दिवश्रद्धेन मारुतेन सुक्रतुः। अनुस्थाद्यवृकाभिरोतिवीरथं महेशनये वाजसादये। उतस्य देवो भुवनस्य सक्षणिस्पष्टाग्नाभिः सजोषाः जोजुभद्रथम्। इडाभगो बृहद्दिवोदरोदसी पूषा पुरन्धिरश्विनावधापतिः। उतद्ये देवी सुभगे मिथो दृशोषा सा नक्ता जगतामपीजुवा। स्तुषे यद्वां पृथिवीरम्यसावचस्थातुश्च मयस्त्रिमया उपस्थिरेः। उत वश्यंसमुशिजामिवश्मस्य हिर्बुद्ध्यो ओज एकपादुता। त्रिनरुकुक्षाः सविता च नो दधेपान्नपादाशु हेमाधियाशमी। एतावो वश्म्यद्यता जयत्रा अदक्षन्नायवो नव्यसेसम्। श्रवस्य वो वाजं चकानाः सप्तिर्नरथ्यो अहतीतिमश्याः। अस्य मे द्यावा पृथिवीर्ता यतो भूतमवित्रेव च सस्यिषाः सतः। ययोरायुः प्रतरन्ते इदं पुर उपस्तुते वसूयुर्वां महोदधे। मानो गुह्यारिप आयोरहन्तभन्मान आभ्योरीरतो दुच्छुनाभ्यः। मानो वियौः सख्या विद्धितस्य नः सुम्नायता मनसा तत्त्वे महे। अहे एळता मनसा सृष्टिमावहदुहानां धेनुं विद्युषीमसश्चतम्। पद्याभिराशुं वचसा च वाजिनं तां हिनोमि पुरोहोत विश्वः। रागामहं सुहवां सुष्ठुदेहुवे शृणोतु नः सुभगा बोधतुत्मनाः। सेव्यत्वपः सूच्याच्छिद्यमानया ददातु वीरं शतदायमुख्यम्। यास्ते राके सुमतयः सुपेशसो याभिर्ददासि दाशुषे वसूनि। ताभिर्नो अद्य सुमनाः उपागहि सहस्रपोषं सुभगेरराणा। सिनीपालिपृथुष्टुकेया देवानामसि स्वसाः। दुषस्व हव्यमाहुतं प्रजां देवि दिद्धिनः। यासु बाहुस्वङ्गुरिः सुषोमाः बहुसूपरी। तस्यै विष्पत्न्यै हविस्सिनी बाल्यै जुहोदन। या गुङ्गोर्यासिनी बाली या रागाया सरस्वती। इन्द्राणीमह्वभूतये वरुणानीं स्वस्तये। आदे पितर्मरुतां सुम्नमेतुमानः सूर्यस्य सन्दृशो युयोधाः। अभिनो वीरो अर्वतिक्षमेत प्रजाये महि रुद्रप्रजाभिः। त्वादत्तेभिरुद्रशन्तमेभिः शतं हिमाः अशीय भेषजेभिः। या अस्मद्वेषो वितरं व्यंहोऽव्यमीवाश्चादयस्वाविशोचीः। श्रेष्ठो जातस्य रुद्रश्रियासि तवस्तमस्तवसां वज्रबाहो। वर्षिणः पारमह्मसस्वस्ति विश्वा अभीधीरपसो युयोधि। मा त्वा रुद्रचुक्रुधामानमोभिर्मा दुष्टुते वृषभमासहूति। उन्नो वीरां अर्पय भेषजेभिर्भिषक्तमन्ताभिषजां शृणोमि। हवेमभिर्हवतेयो हविर्भिरवस्तोमेभिरुद्रं दिशीय। ऋतोदरः सुहवो मानो अस्यै बभ्रुः सुशिप्रोरीरधन्मनायैः। उन्माममन्दवृषभो मरुद्वान् पक्षीयसा नाधमानम्। घृणीवच्छायामरपा अशीया विवासेयं रुद्रस्य सुम्नम्। वा अस्य ते रुद्रमृळया कुर्हस्तो यो अस्ति भेषजो जलाशः। अपभर्तारपसो दैव्यस्याभीनुमा वृषभचक्षमीथाः। प्रबभ्रवे वृषभायश्वितीचे महो महीं सुष्टुतिमीरयामि। नमस्याकल्मलेखिनन्नमोभिर्गृणीमसि त्वेषं रुद्रस्य नाम। स्थिरेभिरङ्गैः पुरुरूप उग्रो बभ्रुः शुक्रेभिः पिपिशे हिरण्यैः। ईशानादस्य भुवनस्य भूरेर्न वा उयोषद्रुद्रादसूर्यम्। अर्हन् बिभर्षि सायकानि धन्वार्हन् निष्कं यजतं विश्वरूपम्। अर्हन् निरन्तयसे विश्वमभ्वन्न वा ओजीयो रुद्रत्वदस्ति। स्तुहि श्रुतम् गर्तसदं युवानम् मृगन्न भीममुपहत्ममुग्रम्। मृळाचरित्रे रुद्रस्तवा नोऽन्यन्ते अस्मन्निव पन्तु सेनाः। कुमारश्चित्पितरम् वन्दमानम् प्रतिनानामरुद्रोपयन्तम्। भूरेर्दातारम् सत्पतिम् गृणीषे स्तुतस्त्वम् भेषजारास्यस्मे। यावो भेषजामरुतः नियाशन्तमावृषणो यामयोगो। यानि मधुरवृणीता पिता नस्ताशञ्चयोश्च रुद्रस्य वश्मि। परिणो हेति रुद्रस्य वृज्याः परिद्वेषस्य दुर्मतिर्महीगात्। अवस्थिरामघवद्भ्यस्तनुष्वमीढ्वस्तोकायतनयाय मृळ। एवावभ्रो वृषभजेकितान यथा देव न हृणीषेण हंसि। पवनशृण्णो रुद्रेह बोधि बृहद्वदेम विदधे सुवीराः। धारापरामरुतो धृष्णोजसो मृगान भीमास्तविषेभिरर्चिनाः। अग्नयो न शुशुचानारुजीषिणो भृमिन्धमन्तो अपगा अवृण्वत। यावो नस्त्रिभिश्चितयन्त खादिनो व्या अप्रियानद्युतयन्त वृष्टयाः। रुद्रो यद्वो मरुतो रुक्मवक्षसो वृषाजनिवृष्ट्याः शुक्र ऊधनि। उक्षन्ते अश्वाङ्गत्याङ्गिवाजिषु नरस्य कर्णैः स्तरयन्त आशुभिः। हिरण्यशिप्रामरुतोदविद्धतः पृक्षं याथ पृषतीभिः समन्यवः। रक्षेता विश्वा भुवनापवक्षिरे मित्राय वासदमाजीरदानवः। पृषदश्वासो अनवभ्रराधसर्जिप्यासो न वयुनेषु धूर्षदाः। इन्धन्वभिर्धेनुभिः पथिभिर्भ्राजदृष्टयः। आहंसासो न स्वसराणि गन्तनमधोर्मदाजमरुतः समन्यवः। आनो ब्रह्माणि मरुतः समन्यवो नरान्न शंसः समनानि गन्तन। अश्वामिव बिभ्यतधेनुमूथनिकर्तादियञ्जलित्रे वाजपेशसम्। तन्नो दातमरुतो वाजिनं रथ आपानं ब्रह्मचितयद्दिवे दिवे। इषं स्तोतृभ्यो वृजनेषु कारवे सनिं मेधामरिष्टं दुष्टरं सहाः। यद्युञ्जते मरुतो रुक्मवक्षसोऽश्वान् रथेषु भगासुदानवः। धेनुर्न शिश्वे स्वसरेषु पिन्वते जनाय रातः विषे महीमिषम्। यो नो मरुतो वृकतादिमर्त्यो रिपुर्तथेमसवो रक्षतारिषः। वर्धयत तपुषा चक्रियाभितमवरुद्रा अशसो हन्तनावधाः। चित्रं तद्वो मरुतो यामचेकिते वृष्ण्यायदूधरप्यापयो दुः। यद्वा आनिदेन पमानस्य रुद्रिया स्थितं जरायजुरतामदाभ्याः। तान्वो महो मरुत एव याव्नो विष्णोरेषस्य प्रभृते हवामहे। हिरण्यवर्णान् ककुहान् यतसृजो ब्रह्मण्यन्तः शंस्यं राध ईमहे। ते दशग्वाः प्रथमा यज्ञमो हिरेते नो हिन्वन्तूषसोऽभ्युष्टिषु। उषानरावीररुणैरपोर्णुते महो ज्योतिषाशु शतागो अर्णसा। ते क्षोणीभिररुणेभिर्नाञ्जिभिः रुद्रारुतस्य सदनेषु मारुतुः। निमेघमाना अत्येन पादसासुश्चन्द्रं वर्णं दधिरे सुपेशसम्। ताङ्गियानो महिवरोधमूतय उपखेदेना नमसा गृणीमसि। त्रिलोनयान् पञ्चहोतॄनभिष्टय आपवर्ततपराञ्चक्रियावसे। यया रत्नं पारयथार्त्यं हो यया निलो मुञ्चतवन्दितारम्। अर्वाची सामरुतो यावभूतिरोषु वाश्रेव सुमतिर्जिगातु। उपेमसृक्षिवाजयुर्वचस्याञ्चनो दधीतनाद्यो गिरो मे। अपान्नपादाशु हेमा कुवित्स सुपेशसस्करति जोषिषद्धि। इमं स्वस्मै हृद आसुतष्टं मन्त्रं गोजेम कुविदस्य वेदत्। अपान्नपादसूर्यस्य वह्ना विश्वान्यर्यो भुवनाजजान। समन्यायन्त्युपयन्त्यन्याः समानवोर्वन्नद्यः पृणन्ति। तमोषु जिंशुचयोदीदिवां समपान्नपादं परितस्थुरापाः। तमस्मे रायुवतयो युवानं नरमृज्यमानाः पर्यन्त्यापाः। स शुक्रेभिः शिक्ववीरेव तस्मै दीदायानिध्मो घृतनिर्णिगप्सो। अस्मै तिस्रो व्यथ्याय नारीर्देवाय देवेर्दिदिशन्त्यन्नम्। कृता इवोपहि प्रसर्स्रे अप्सु स पीयूषन् दयति पूर्वसूनाम्। अश्वस्याद्रजनिमास्य च स्वर्द्रुहो रिषः संवृतः पाहि सूरेण। आमासु पूर्षु परो अप्रमृश्यन्नारातयो विनशन्नाकृतानि। स्वादमे सुदुःखायस्य धेनुस्वधां पीपाय सुध्वन्नमत्ति। सो अपान्नपादूर्जयन्नप्स्वा अन्तर्वसुदेयाय विधते विभाति। यो अप्स्वा शुचिना दैव्येन ऋतावाजस्रउर्विया विभाति। मया इदन्या भुवनान्यस्य प्रजायन्ते वीरुधश्च प्रजाभिः। अपान्नपादाह्यस्थादुपस्थं जिह्मानामूर्ध्वो विद्युतं वसानः। तस्य ज्येष्ठं महिमानं वहन्तीर्हिरण्यवर्णाः पर्यन्ति जल्पीः। हिरण्यरूपः स हिरण्यसन्दृगपान्नपात्सेतु हिरण्यवर्णः। हिरण्यजात्पर्योनेर्निषद्या हिरण्यदाददत्यन्नमस्मै। तदस्यानीकमुदचारुनामापीच्यं वर्तते न पुरपाम्। यमिन्धते युवतयः समित्था हिरण्यवर्णं कृतमन्नमस्य। अस्मै बहूनामवमाय सख्ये यज्ञैर्विधेम नमसा हविर्भिः। संसारुमार्मिदिशामि विल्मैर्दधाम्यन्नैः परिबन्धऋग्भिः। स ईं वृषा आजनयत्ता सुगर्भं स ईं शिशुर्धयति तं रिहन्ति। सो अपान्नपादनभिम्लातवर्णोऽन्यस्येवेह तन्वा विवेश। अस्मिन् पदे परमेतस्थिवां समध्वस्मभिर्विश्वः आदिदिवांसम्। आपो नत्रे घृतमन्नं वहन्ति स्वयमत्कैः परिदीयन्ति जह्वीः। अयां समग्ने सुक्षितिं जनायायां समुमघवद्भ्यः सुवृत्तिम्। विश्वं तद्भद्रं यदवन्ति देवा बृहद्वदेम विदथे सुवीराः। तुभ्यं हिन्वानो वसिष्ठगा अपोधुक्षन्त्सीमभिभिरद्रिभिर्नराः। वीरेन्द्र स्वाहा प्रहुतं वषट्कृतं होत्रादा सोमं प्रथमो य ईशिषे। यज्ञैः सम्मिश्लाः पृषतेभिरृष्टिभिर्यामञ्छुभ्रासो अञ्जिषप्रिया उत। आसद्या बर्हिर्भरतस्य सूनवः पोत्रादा सोमं पिबता दिवो नरः। अमे वनः सुहवा आहिगन्तननिबर्हिषि सदतनारणिष्टन। अथा मन्दस्वजुषाणो अन्धसस्पष्टर्देवेभिर्जनिभिः सुमद्गणः। आवक्षि देवामिह विप्रयक्षि चोषन्होतर्निषदायो निषुत्रिषु। प्रतिभिः प्रस्थितं सौम्यं मधुपिबाग्नेध्रात्तव भागस्य तृप्नुहि। एषस्य ते तन्वो नृम्णवर्धनः सह ओजः प्रतिविबाह्वोर्हितः। तुभ्यं सुतो मघवन्तुभ्यमावृतस्त्वमस्य ब्राह्मणादातृपद्भिव। जुषेथां यज्ञं बोधतं हवस्य मे सत्तो होता निविदः पूर्व्या अनु। अच्छा राजानानमहेत्यावृतं प्रशास्त्रादापिबतं सौम्यं मधु। इति द्वितीयाष्टके सप्तमोऽध्यायः।